श्री अय्यप्प पञ्चरत्नम् लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भोः प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा अस्मत्कुलेश्वरं देवमस्मत्शत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा पाण्ड्येशवंशतिलकं केरले केलिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहं स्वामिये शरणमय्यप्पा पञ्चरत्नाख्यमेतज्जो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे स्वामिये शरणमय्यप्पा स्वस्ति।